गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्चिमाक्षस्थिरचक्राः स्थिरैरङ्गेषु स्वस्तम्भिः यशेमो देवैतं यदायुः। ॐ स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्ति। ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं गच्छासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं सर्वं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं हृदं वच्मि सत्यं वच्मि अवत्वम् अवक्तारम् अवशोतारम् अवधातारम् अवधातारम् अवानुचानमशिष्यम् अवपश्चातात् अवपुरस्तात् अवोद्रातात् अवदक्षिणातात् अवचोद्वातात् अवादरातात् सर्वतो मां पाहि पाहि समं तात् त्वं माद्मयस्तं चिन्मये त्वं माद्मयस्तं ब्रह्ममये त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्तो जायते सर्वं जगदं तत्तो सृजति सर्वं जगदं प्रेमेवेशति सर्वं जगदं त्रैपत्येति त्वं भूमिरामो नलो विलो नमः त्वं जगत्प्रदामि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं भूलाधारो सतोऽनित्यं त्वं शक्तित्रयात्मकः त्वं योगियोगिनायनित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं अस्तं चन्द्रमास्तं त्वं भूस्वरो गणादिपुरोच्चार्य वन्दादि अनन्तरम् अनुस्वारपतनः अर्धेपुरुषं तारेण रुद्रम् एकदन्तं मनस्सूपं दकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुत्तररूपं नागसन्धानं सैनिता सन्धिः सैषा गणेश नित्या करुऋषि नित्यं गायत्री जलः गणपतिव देवता। ॐ गणपते नमः। एकदन्ताय विगणे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात्। एकदन्तं चतुरस्तं पार्श्विकं पुष्पितारितं सुवर्णहस्ते विदनानं भूषितं रक्तं लम्बोदरं शुक्लवतं रक्तवासं रक्तगन्धानं पूजितं रक्तादेव विद्युत्कारर्चितम् आविर्दृष्ट्यादे प्रभुते पुरुषासनम् एवं ध्याननित्यं योगिनां वरः नमो ब्रह्मपते नमो गणपते नमो प्रतपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नाशेष सुताय श्रीवरदमूर्ते नमो नमः।